ततः शुद्धोदकं समर्पयामि। ॐ त्वां गन्धर्वा अखनस्तां ब्रह्मस्तां बृहस्पतिः पावौखले सोमो राजा विद्वान् यक्षमाजमुच्यत गन्धद्वाराङ्गुलादरसां नित्यपुष्टां गरीषणीं ईश्वरीं सर्वभूतानां तामिहो भवेश्रियं गन्धं समर्पयामि। अलङ्करणार्थं समर्पयामि। ॐ मक्षन्नमि मदन्तः वा प्रिय अधोषत अस्तौषत शुभानवो वितानमिष्टयामति यो जानविन्दुते हरिः। ततः ओखदीः प्रतिमोदध्वं पुष्पवतीः प्रसूवतीः अस्वादिवनिरूढः पारिष्णवः माल्यादीनि सुगन्धिनी मालत्यादीनि वै प्रभु मया हितानि पुष्पाणि पूजार्थं प्रतिगृहतां पुष्पं पुष्पाल्यां च समर्पयामि। ॐ काण्डात् परोहन्ति परुषः परशस्परीवानो दुर्विप्रतनु सहस्रेण शतेन च ध्रुवाङ्क्रां च समर्पयामि। ततः नानापरिवद्रव्यं च समर्पयामि। ॐ अहिरेव भोगैः पर्येति बाहु जायां हेतिं परिवा ॐ ब्रह्मज्ञानं प्रथमं पुरस्ताद्विषीमतः सुरुचवेन आवह सवज्ञा उवमा सविष्टाः सतश्च योनिम् सतशिव ब्रह्मसूत्रं समर्पयामि। यज्ञोपवीतं ब्रह्मजापतेरसहस्रं पुरस्तात् आयुष्मग्नं प्रथमजुसुब्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतान् दुयाचमनीयं समर्पयामि। ततः सिन्धुनियागदेद सिन्धूरियुक्ताध्वनेषु घनाशो वातप्रव्यः पतन्ति हिवाः विकस्य धारा अरुभो न वाजे काष्ठाभिन्दनुपिन्नमानः सिन्द्रं सौवनवृतं सौभाग्यं सुखवर्धं सुखं कामदं चैव सिन्धुं परिध्यताम् अहिरेव भोगैः पर्येति बाहु जायां हेतिं परिबाधमानः वत्सरो विद्वा विद्वान् भविनान् भवान् पुमागुं सम्परिपा विश्वतः। ॐ कुङ्कुं कामरादुग्धं दुग्धं कामसम्भवं कुङ्कुमार्चितो देवतो शान्तिं प्रेक्ष्मे। ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं प्रतिवेदनं उर्वारुकमिव बन्धनान् मृत्युर्मुक्षमामृतात्। ऐसी बिल्पत्रे उतराती। ॐ नमो बिल्मिने च कवचिने च नमो बर्मिणे च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुम्दुभ्याय च अनन्याय च त्रितलं त्रिनाकारं त्रिनेत्रं चोर्तिधायुधं त्रिजन्मपापसंहारं बिल्वपत्रं देवार्पणम्। ततः शमीपत्रम् ॐ शन्नो देवीरविषय आपो भवन्तु पीडये शन्नो देवीरविस्त्रुवन्तु नः शमी शमेते पावं शमीरोहितं श्रीधारिं च अर्जुनबाणानां रामस्य परिवादिनीं शमीपुत्रं च समर्पयामि। ततः धूपम् अक्षयछोडि ॐ धूरसिधुर्वधुर्वन्तं धुर्वति युष्मान्धुर्वतितं भयं धुर्वामः देवानावसिमहितमं प्रतितमं जुष्टतमं देवहूतमं चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोताद्वायुषप्राणस्य मुखात् अग्निरजायतः हस्तौ प्रक्षाल्य ॐ नाभ्यायासीदन्तरिक्षगुं कृष्णमवर्तत स्वजाभूमितः श्रोत्रान्धकालोकान् कल्पयन् व्यासविद्याप्रदर्शयित प्राणाय स्वाहा पानाय स्वाहा समानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा मध्ये मध्ये पानीं जलमुत्लापोषणमुखे आचमनीं हस्तप्रक्षालनार्थे जलं समर्पयामि। ॐ अगुंसुनाते अगुंसुः प्रजतां परुखा परुः गन्धस्थैषो भवतु मदाय रसो अच्युतः करोतु ददाथे चन्द्रं च समर्पयामि। ॐ जत्पुरुषेण हविखा देवायजमतन्वसन्तोऽस्यासीदाज्यं ग्रीक्वैद्वः शरद्धवीः पुङ्गिफलं महादिव्यं नागवेदलुतेलाङ्गलं पुङ्गिफलं सुताम्बूलं च समर्पयामि। ततः फलफुली ॐ जाः फलिर्या अफला जास्तपुष्पिणी बृहस्पति प्रसूस्तांसानो मुञ्चन्तु गुंहसः इदं फलोदं समर्पयामि। ततः दक्षिणा हिरण्यदक्षिणाम् ॐ हिरण्यगर्भः